ॐ महालक्ष्मी नमः महालक्ष्मीस्तोत्रं रं लक्ष्मी जयलक्ष्मी जगन्माता लक्ष्मी परात्परे कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय ललिते रमे जय देवीश्वरी हृदे जय दिदे नम सहस्रशीर्षाय सहस्राननलोचने नम सहस्रहस्तार्च पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी, महतोऽपि महीयसी अतलं ते स्मृतोपादो वितलन् जानुनी तव रसातलङ्कटिस्थे च कुक्षिस्ते पृथिवीमता हृदयम्भुः स्वस्थेस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशा कर्णा भुजासुरा मुरुस्तस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मता क्रीडाते लोकरचना सखा ते परमेश्वर आहारस्ते सदानन्दो वासस्ते हृदयो हरे ऋष्यानृष्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाकुसुमानि ते धर्माद्या च कालाद्याहितयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनु स्वा स्वदाकारो सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्ते गरुहा प्रभातं वसरन्तव आदोदया धर्मपत्नी ससर्जनिखिल प्रजा वृत्तात्म व्यापिनी लक्ष्मी मोहिनी तथा परा इदानी दृश्य से ब्राह्मी नारायणी प्रियशंकरी नमस् महालक्ष्मी गज मुख्य नमो नम सर्वशक्ते सर्वधात्रे महालक्ष्मी नमो नम या सर्ज विराज ततो जं विष्णुमीश्वरं रुदं तथा सुराग्रंश्च तस्मै लक्ष्मै नमो नमः ऋगुणाय निर्गुणाय हरिण्यै तै नमो नमः